रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः अष्टमः पाठः त्रिवर्णः ध्वजः। केचन बालकाः काश्चन बालिकाश्च स्वतंत्रता दिवसस्य ध्वजारोहण समारोहे सोत्साहं गच्छन्तः परस्परं संलपन्ति। देवेशः अद्य स्वतंत्रता दिवसः अस्माकं विद्यालयस्य प्राचार्यः ध्वजारोहणं करिष्यति। छात्राश्च सांस्कृतिक कार्यक्रमान् प्रस्तोष्यन्ति। अन्ते च मोदकानि मिलिष्यन्ति। देविडः शुचे जानासि त्वं अस्माकं ध्वजः कीदृशः? शुचिः अस्माकं देशस्य ध्वजः त्रिवर्णः इति। सलीमः रुचे अयं त्रिवर्णः कथम्? रुचिः अस्मिन् ध्वजे त्रयः वर्णाः सन्ति अतः त्रिवर्णः। किं त्वम् एतेषां वर्णानां नामानि जानासि? सलीमः अरे केशरवर्णः श्वेतः हरितः च एते त्रयः वर्णाः। देवेशः अस्माकं ध्वजे एते त्रयः वर्णाः किं सूचयन्ति? सलीमः शृणु केशरवर्णः शौर्यस्य श्वेतः सत्यस्य हरितस्य समृद्धेः सूचकाः सन्ति। किम् एतेषां वर्णानाम् अन्यदपि महत्त्वम्? डेविडः आम् कथं न, ध्वजस्य उपरि स्थितः केशरवर्णः त्यागस्य उत्साहस्य च सूचकः, मध्ये स्थितः श्वेतवर्णः सात्विकतायाः शुचितायाः च द्योतकः, अधः स्थितः हरितवर्णः वसुन्धरायाः सुषमायाः उर्वरतायाश्च द्योतकः। तेजिन्दरः शुचे ध्वजस्य मध्ये एकं नीलवर्णं चक्रं वर्तते। शुचिः आम् आम् इदम् अशोकचक्रं कथ्यते। एतत् प्रगतेः न्यायस्य च प्रवर्तकं। सारनाथे अशोकस्तम्भः अस्ति, तस्मात् एव एतत् गृहीतम्। प्रणवः अस्मिन् चक्रे चतुर्विंशतिः अराः सन्ति। मिरि भारतस्य संविधानसभायां 20 जुलाई 1947 वर्षे समग्रतया अस्य ध्वजस्य स्वीकरणं जातम्। तेजिन्दरः अस्माकं त्रिवर्णः ध्वजः स्वाधीनतयाः राष्ट्रगौरवस्य च प्रतीकः, अत एव स्वतन्त्रतादिवसे गणतन्त्रदिवसे च अस्य ध्वजस्य उत्तोलनं समारोहपूर्वकं भवति। जयतु त्रिवर्णः ध्वजः, जयतु भारतम्। शब्दार्थः त्रिवर्णः ध्वजः तीन रंगों वाला झंडा। संलपन्ति वार्तालाप करते हैं करती हैं। प्रस्तोष्यन्ति प्रस्तुत करेंगे। मोदकानि लड्डू। ऊर्जस्वितायाः ऊर्जा की। अराः तीलियां। उत्तोलनम् ऊपर उठाना फहराना।